नमस्सर्वेभ्यः सुस्सायं च। अद्य भारतीय वैदिक अवैदिकदर्शनप्रमुखसिद्धान्तानां परिचयं कुर्मः। अस्मिन् भारतवर्षे विद्यासु सर्वश्रेष्ठः आध्यात्मविद्यायाः महत्त्वस्वरूपादीनाम् आविर्भावः तु मनुस्मृतिः नामकग्रन्थे दृश्यते। निखिलमानवकल्याणार्थं स्मृतिकर्ता महर्षि मनुमहोदयस्य सत्यकथनं प्रमाणितः भवति यत् एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति मनुस्मृतौ। दर्शनस्य अर्थः उपयोगिता च तत्त्वानां साक्षात्कारः एव दर्शनं। जीवनस्य व्याख्या एव दर्शनं। येन शास्त्रेण तत्त्वज्ञानम् अर्थात् यथार्थज्ञानम् आत्मसम्बन्धिज्ञानं वा साध्यते तद्दर्शनशास्त्रम्। प्रत्येकमानवाः दृश्य अदृश्यो वा जगद्विषयकः कतिपयश्रद्धाः विचाराः कल्पनायाः एकः समुदायमात्रः वर्तन्ते। मानवीयकार्यविधानस्य आधारशिला मानवीयविचारधारा वर्तते। यथा गीतायां यो यच्छ्रद्धः स एव सः इति भगवद्गीतायां 17 अध्याये 3 श्लोकः। अर्थात् श्रद्धायाः अनुरूपमेव मनुष्यः भवति। तेषां कार्यप्रणाली निश्चितः भवति। तदनुरूपमेव फलस्य उपलब्धिः भवति। भारतीयवाङ्मयवृक्षस्य फलमेव दर्शनं। जीवनसम्बन्धि सर्वाणि तत्त्वानि दर्शनशास्त्रे वर्णितानि। जगदुत्पत्तिविषये मनुष्यः सदैव जिज्ञासुः अभवत्। अनेके प्रश्नाः जायन्ते तस्य मनसि यत् अस्य सुव्यवस्थितजगतः कः अधिष्ठाता स्रष्टा वा अस्ति? आत्मा कः? किं ब्रह्म? मृत्युपरान्त आत्मा कुत्र गच्छति? दर्शनशास्त्रं जीवमात्रजगतः स्वरूपस्य मीमांसा करोति। अतः दृश्यते अनेन इति दर्शनं। दर्शनशब्दस्य अर्थः चरितार्थः भवति। वस्तूनां सत्यभूततात्विकस्वरूपस्य दर्शनं। भारतीयदर्शनकारः दुःखत्रयः अर्थात् आध्यात्मिक आधिभौतिक आधिदैविक दुःखत्रयाणां त्राणाय व्यावहारिक लोकोपकारिणी उपयोगिता प्रतिपादयन्ति। भारतीयदर्शनस्य द्वे शाखे स्तः आस्तिकः नास्तिकः। आस्तिकदर्शनेषु सांख्यः योगः न्यायः वैशेषिक मीमांसा वेदान्तः चेति षड्दर्शनानि सन्ति। नास्तिकदर्शनेषु चार्वाक बौद्धं जैनं चेति 3 दर्शनानि सन्ति। वेदानुकूलं दर्शनम् आस्तिकदर्शनं। वेदविरोधिदर्शनं नास्तिकदर्शनमिति कथ्यते। दर्शनस्य प्रमुखाः सिद्धान्ताः। समस्तदर्शनानां सिद्धान्तेषु मतभेदः अस्ति। परन्तु सर्वेषु दर्शनेषु पुरुषार्थसाधनानि चर्चितानि सन्ति। षडास्तिकदर्शनानां प्रयोजनमपि बन्धनानि विमोच्य मोक्षाय प्रेरितकरणं वर्तते। सर्वे एव जीवजगद्बन्धन दुःख ज्ञान अज्ञान राग विराग मोक्षादीनां विवेचनं कुर्वन्ति। वैदिकधर्म एव सर्वोत्तमधर्मः। धर्माचरणं जीवनस्य प्रमुखं कर्तव्यं। कर्मानुसारं जीवः फलं भुङ्क्ते।
कर्मानुसारी वर्णव्यवस्था। आत्मतत्त्वसाक्षात्कारस्य सिद्धान्तः, तत्त्वज्ञानस्य सिद्धान्तः, ब्रह्मतत्त्वस्य सिद्धान्तः, पदार्थमीमांसायाः सिद्धान्तः, प्रमाणमीमांसायाः सिद्धान्तः, चित्तवृत्तिनिरोधात्मकं सिद्धान्तः, मोक्षादीनां विवेचनात्मकं सिद्धान्तः। साङ्ख्यदर्शनशास्त्रस्य प्रमुखसिद्धान्तः। साङ्ख्यदर्शनस्य आद्यः आचार्यः कपिलः। सिद्धान्तः तु सत्कार्यवादः। एवं प्रकृतिः पुरुषः चेति द्वे मूलतत्त्वे अनयोः एव सम्बन्धात् जगदुत्पद्यते। प्रकृतिः जडा, पुरुषः चेतनः। पुरुषसम्बन्धात् प्रकृतौ क्रिया। सत्कार्यवादः अत्र समर्थितः। योगदर्शनशास्त्रस्य प्रमुखसिद्धान्तः। योगदर्शनस्य आदि आचार्यः महर्षि पतञ्जलिः वर्तते। चित्तवृत्तिनिरोधात्मकम् अष्टाङ्गयोगस्य सिद्धान्तः प्रमाणविपर्ययनिद्रास्मृतयः इत्येताः सन्ति चित्तस्य पञ्चवृत्तयः। सः च अयम् ईश्वरः क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेषः ईश्वरः। न्यायशास्त्रस्य प्रमुखसिद्धान्तः। आदिप्रवर्तकः गौतमः। कार्यकारणसिद्धान्तः प्रमुखः। प्रमाणप्रमेयसंशयप्रयोजनेत्यारभ्य हेत्वाभासाश्च यथोक्ताः इत्येतत्पर्यन्तं तदिदं 5 अध्यायात्मकं न्यायशास्त्रम्। मानाधीनामेयसिद्धिः एवं लक्षणप्रमाणाभ्यां वस्तुविनिर्णयः इत्यनेनापि प्रमाणभूतेन वाक्यद्वयेन न्यायशास्त्रस्य महदेव महत्त्वं समुद्गीयमानं भवति। वैशेषिकदर्शनशास्त्रस्य प्रमुखसिद्धान्तः। वैशेषिकदर्शनस्य आचार्यः कणादः। अध्यारोपः वैशेषिकदर्शनस्य महत्त्वपूर्णसिद्धान्तः। वैशेषिके 3 हेत्वाभासाः स्वीकृताः। इदं दर्शनं सर्वशास्त्रोपकारकम्। आदिमं सूत्रं धर्मविशेषप्रसूतात् द्रव्यगुणकर्मसामान्यविशेषसमवायानां पदार्थानां साधर्म्यवैधर्म्याभ्यां तत्त्वज्ञानां निःश्रेयसाधिगमः। अस्मिन् दर्शने परमात्मा तु ईश्वर अपरनामा जीवात्मनः भिन्नः एव। वैशेषिकदर्शनस्य पदार्थशास्त्रत्वेन 7 पदार्थाः। मीमांसादर्शनशास्त्रस्य प्रमुखसिद्धान्तः। कर्मकाण्डपरकं दर्शनं पूर्वमीमांसा, ज्ञानकाण्डपरकं दर्शनम् उत्तरमीमांसा इति प्रोच्यते। मीमांसादर्शनशास्त्रस्य आचार्यौ महर्षि जैमिनि आत्रेयौ स्तः। मीमांसायाः चर्चा वेदस्य संहितायाम् उपनिषदि ब्राह्मणग्रन्थेषु च प्राप्यते। कुमारिलः श्लोकवार्तिके धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम् इति। बादरायणेन कर्मफलदात ईश्वरः मन्यते। जैमिनिना कर्मणा एव फलदातृत्वं प्रदर्शितम्। अत एव मीमांसकाः निरीश्वरवादिनः उच्यन्ते। वैदिकधर्मज्ञानाय मीमांसाध्येतव्यमस्ति। वेदस्य नित्यशब्दसमूहात्मकत्वात् तस्य नित्यत्वं सिद्ध्यति। मीमांसकः वेदस्य अपौरुषेयत्वमेव प्रमाणीकरोति। वेदान्तदर्शनशास्त्रस्य प्रमुखसिद्धान्तः। अध्यारोपः वेदान्तदर्शनस्य महत्त्वपूर्णसिद्धान्तः। यथा वेदान्तसारे असर्पभूतायां रज्जौ सर्पारूपवत् वस्तु
अन्यवस्त्वारोपो अध्यारोपः। वेदान्तो वेदस्य अन्तिमः भागः अवसानभागः इति विग्रहेण उपनिषत् उच्यते। उपनिषत् एव प्राचीनैः वेदान्तशब्देन उक्ताः। वेदान्तस्य विवर्तवादः सोऽयं विकासः वेदान्तपर्यवसायितां बोधयति दर्शनानाम्। अज्ञाननाशे सति सर्वं जगद्ब्रह्ममयं सदैव अनुभवगोचरीभूतं भवति। चार्वाकदर्शनं। चारुवाक् इति निर्वचनं चार्वाकशब्दस्य। बृहस्पतिप्रणीतमिदं दर्शनं। चारुः सुन्दरं, वाकः वाक् वचनं। यस्य इति यौगिकव्युत्पत्त्या सुन्दरवचनप्रतिपादनपरं दर्शनम् इत्यर्थः लभ्यते इति। चार्वाकदर्शने पृथिवी जलतेजो वायवः चेति सन्ति केवलं चत्वारि द्रव्याणि प्रत्यक्षप्रमाणजन्यज्ञानविषयीभूतानि। प्रत्यक्षमेव केवलं प्रमाणम्। इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं हि तत्। शरीरमेव जीवः। सृष्टिः स्वभावतः एव जायते, न तत्र ईश्वरापेक्षा। ईश्वरः नास्त्येव। यथा यावज्जीवेत् सुखं जीवेत् तृणं कृत्वा घृतं पिबेत् भस्मीभूतस्य देहस्य पुनरागमनं कुतः। त्रयो वेदस्य कर्तारो भाण्डधूर्तनिशाचराः। बौद्धदर्शनं। बौद्धदर्शनं जैनदर्शनात् उत्तरकाले प्रचलितमभवत्। बौद्धदर्शनस्य भागद्वयं वर्तते। धार्मिकः भागः, दार्शनिकः भागः च। बौद्धानां मते जीवः जगच्चेत्युभयमपि अनित्यं प्रत्यक्षपरिणामशालि च। क्षम्यतां। बौद्धानां मते जीवः जगच्चेत्युभयमपि अनित्यं प्रतिक्षणपरिणामशालि च। बौद्धदर्शनस्य प्रस्थानं चतुर्था विभज्यते। वैभाषिकाः बाह्यार्थप्रत्यक्षमङ्गीकुर्वन्ति। सौत्रान्तिकाः बाह्यार्थमनुमेयमाहुः। योगाचाराः विज्ञानवादिनः। माध्यमिकाः शून्यवादिनः। जैनदर्शनम् अथवा अर्हतदर्शनम्। अर्हत इमे अर्हताः इति जैनाः। इमे च अर्हता जैनपदजन्यबोधविषयतावन्तः सन्तः अर्हत्पदसम्बोध्यं तं स्वीयं देवं समुपासते इति। बौद्धदर्शनात् पूर्वतनं महावीरेण रागादिरिपवः जिता इत्यसौ। जिन् शब्देन उक्तः। तदीयतया दर्शनमिदं जैनदर्शननाम्ना अपि अभिहितम्। दिगम्बरश्वेताम्बराख्यसम्प्रदायद्वयस्य इदमेव बीजम्। जैनदर्शने मा हिंस्या सर्वभूतानि इत्यनया श्रुत्या पुष्टीकृतः। अहिंसा परमः धर्मः। अयमेव उपनिषत्सु वर्णितः सिद्धान्तः।
परमसिद्धान्तत्वेन मान्यत्वेन च अङ्गीकृतः वर्तते इति भारतीय वैदिक अवैदिक दर्शन प्रमुखसिद्धान्तानां सामान्यपरिचयम् अकरवम्। अग्रे सांख्यतत्त्वानां विषये श्वः पठामः। धन्यवादः।